ते रुद्रमण्यभूतो दैहवे नमः बाहुभ्यामुदते नमः जाते रुद्रशिवातनुरघोरा पापकाशिनी दयानुस्तन्वा सन्तमया विलिगन्सा विशाखसे यामि कुङ्गिरिसन्दहस्ते विवर्गस्तवे शिवाङ्गिरिततां गुरुमाहि गोंसेः गुरुघञ्जगत्त शिवेन वत्सात्वा गिरिसाक्षावदामसे स्थानः सर्वविजगदस्मगो सुमना सत्त अद्य भोतलविभक्ता प्रथमोदैभ्यो विदक्काहिंस सर्वं जातधान्योदराचेः पराशुभ असौ ताम्रो अरुणौ तव प्रो सुमङ्गलः जय जय नुगोरुद्राभूतो दक्षिणाः सहस्रसो वैखा गुहेडैमय असौ जो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपाद्रिसन्नद्रिसन्नदहार्यः सदृष्टो मिडियादिना नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुके अथो देशत्वानो अन्तेभ्यो करन्नमः प्रभुं तदन्मराज्ञोर्जन्म जास्तते हस्तैकवः पराता भगवोपविचन्दनो कपर्दिनो विशल्यो बाणवाउत अने सन्नसजायिखवावरसनेङ्गदिः जाते हे तिर्मी दुष्टमोते भूते धनो तयास्मान् विश्वमया परिभुजा परिदेन्मनो हेतुरस्मान् मिळतु विसदातो जयकृतस्वारे अस्मन् निदेहितम् अवतदनिष्ठको सहस्राक्षते खुदे निश्रितज्ञानां मुखा शिवो नः सुमना भवान् नमस्तायुधे उभाभ्यामुदते नमो बाहुभ्यन्तपदन्मने मानो महान्तमतमानो अर्भकं मानो चन्द्रमानो सुतं मानो पदेहि पितरं मोतमातरं मानः प्रियस्तन्वरुतरिरेखा मानस्तोके दनये मानायिखि मानो गोखुमानो अस्य कुरेरिका मानो वीरानुद्रभामिनो बधिरेखमन्दः सदमित्वा हवामय नमो हिरण्यबाहवे सेनान्येदिशाञ्चपदे नमो नमो वक्षेभ्यो हरिकेशेभ्यः पशूनां पदे नमो नमः सक्विञ्जराय दुःखीमदेवतीनां पदे नमो नमो हरिकेशाय उपवेदिने पुष्टानां पदे नमो नमो बबलुसाभ्याधिने नानां पदे नमो नमो भवस्येते जगतां पदे नमो नमो रुद्राय तदायने क्षेत्राणां पदे नमो नमः सूताय अन्दैपनानां पदे नमो नमो रोहितास्तपदे वृक्षाणां पदे नमो नमः वारिवस्कृतायो खदीनां पदे नमो नमो मन्त्रिणे वाणिजक्षाणां पदे नमो नमो चैघोखाय क्रन्दय देवतीनां पदे नमो नमः कृष्णाय दया धावते सतनानां पदे नमो नमः सहमानाय निप्यादिनाभ्याधिनीनां पदे नमो नमो निखङ्गिणे कुकुभास्ते नानां पदे नमो नमो निचेरवे परिसराय रण्यानां पदे नमो नमो वञ्चते बलिवञ्चते स्थायूनां पदे नमो नमो निखङ्गिणे कुतिमस्ते श्राणां पदे नमो नमः श्रीकायभ्यो जिगाकुशभ्यो मिश्रतां पदे नमो नमो शिवद्भ्यो नक्तञ्जर कृन्दानां पदे नमः नमो स्नेहिणे गिरिचराय कुलञ्चानां पदे नमो नमो किमद्भ्यो धन्वाभ्यस्तवो नमः सद्भ्यो नमो नमः विसृजद्भ्यो विदुभ्यस्तवो नमो नमः सपद्भ्यो जागृतस्तवो नमो नमः शयानेभ्यासिनेभ्यस्तवो नमः सुभ्यो धापतिस्तवो नमो नमः सभापतिभ्यस्तवो नमो नमः सेभ्यो सपतिभ्यस्तवो नमो नमः अभ्यादिनीभ्यो विदन्तिभ्यस्तवो नमो नमो गणविस्त्रिमादिभ्यस्तवो नमो नमो गणेभ्यो गणपतिभ्यस्तवो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यस्तवो नमो नमो कस्येभ्यो कस्यपतिभ्यस्तवो नमो नमः विरूपेभ्यो विश्वरूपेभ्यस्तवो नमो नमः सेनाभ्यः सेनानिभ्यस्तवो नमो नमो रथेभ्यो अरथेभ्यस्तवो नमो नमः छत्रेभ्यः सङ्ग्रहेतृभ्यस्तवो नमो नमो महद्भ्यो अर्भकेभ्यस्तवो नमः नमस्तक्षद्भ्यो रथकारेभ्यस्तवो नमो नमः कुलालेभ्यः कर्मालेभ्यस्तवो नमो नमः निखादेभ्यः पुञ्जिष्टेभ्यस्तवो नमो नमः स्वनिभ्यो मृगेभ्यस्तवो नमो नमः सभ्यः सपदिभ्यस्तवो नमो नमो भवाय च रुद्राय च नमः सर्वाय च वसुपते च नमो नीलग्रीवाय च कंठाय च नमः कपर्दिने च केशाय च नमः सहस्राक्षाय च सदन्वने च नमो गिरिशयाय च विष्टाय च नमः मीढुष्टमाय च खुमते च नमो रस्वाय च वामनाय च नमो बृहते च परिखेशे च नमो वृद्धाय च सुवृते च नमो ग्र्याय च प्रथमाय च नमः आसवे च जिराय च नमः शीघ्राय च शीभ्याय च नमो ऊर्म्याय च वसन्याय च नमो नादेय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च वज्ञाय च नमः सोभ्याय च वृत्सल्याय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमो उर्वर्जाय च खल्याय च नमो वन्याय च क्षाय च नमः सर्वाय च वृत्सर्वाय च नमः सुखेणाय च सुरथाय च नमः सूराय च विवेदिने च नमो बिल्मिने च कवचने च नमो वर्मिणे च वर्धिने च नमः श्रुताय च सुदेनाय च नमो दन्दुभ्याय च हनन्याय च नमो विष्णवे च प्रमिषाय च नमो निखङ्गिणे च खुदिमते च नमः तीक्ष्णे कवे च युदिने च नमः स्वायुधाय च सदन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सर्वस्याय च नमो नादेय च वैसन्दाय च नमः गोप्याय च वट्याय च नमः वेद्याय च तप्याय च नमो मेघ्याय च विद्याय च नमो वरेख्याय च वरेख्याय च नमो वाद्याय च रेख्याय च वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च ताम्राय च अरुणाय च नमः संगवे च बुधवसे च नमः उग्राय च भीमाय च दूरे पदाय च नमो ग्रे पदाय च नमो आन्ध्रे च अनीसे च नमो विक्षेभ्यो श्रीभ्यो नमस्ताराय नमः संभवाय च नमो भवाय च नमः शंकराय च
शिवोत्तराय च नमः शिवाय च शिवधराय च नमः पार्थ्याय च वार्ध्याय च नमः प्रतरणाय च तरणाय च नमः तीर्थ्याय च कुल्याय च नमः सख्याय च भेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किग्गोंस्थिलाक्षयणाय च नमः कपर्दिने च वलस्तये च नमः हिरण्याय च प्रपथ्याय च नमः वज्याय च गोष्ठ्याय च नमः स्थल्याय च गह्याय च नमः हृदयाय च निवेख्याय च नमः काट्याय च गौहरेष्ठाय च नमः सुख्याय च हरिद्याय च नमः पाकुसभ्याय च रस्याय च लोप्याय च लप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गरमाणाय च विघ्नते च नमः आखिदते च नमः खिदते विकुल नमः कृतस्तवो नमो नमः वाहकिरिकेभ्यो देवानागुर्देभ्यो नमकेभ्यो नमक्षिणकेभ्यो नमः अनिर्हतेभ्यः द्रापे अन्नसुस्पदे दरिद्रलोहिता साम्प्रजानां मेघां वसूनां महावीर्मारुङ्मोचनः किञ्चनामवत्त इमा रुद्रातपसेकवर्धिने चैतवीराभिरामेवदे यथा समसद्धिपदे चतुर्पदे विष्णुग्रामे अस्मिन्नादुरं याते रुद्रशिवातनोः शिवाविश्वावेकजे शिवा रुद्रशिवेकजिरानुमृडजीवसे परिणो रुद्रसे त्रिमृत्वपरित्वे खस्तुर्मदृगायोः अवस्थिराभूततनुत्वमीड्वस्तुवकायतनमृड मीढुसुतमस्यवतमस्यवो नः सुमना भव परमे विक्षायजन्मुखितं वसानः सर्विनागं विदागहि विकिरिद्रविलोहित नमस्ते अस्तु भवः जास्ते सहस्रकमेतेन सुन्दुदाः सहस्राणि सहस्रसो बाहुहस्तवेदय तासामि शानो भुवा पराचीनां खाकृते ख्यातः सहस्राणि चे रुद्रादिभूम्यां देखागुसहस्रयोजने वदन्मानि तन्मसि अस्मिन् महत्तरणवेन्द्रक्षे भवादि देखागुसहस्रयोजने वदन्मानि तन्मसि नीलग्रीवाः श्रीकण्ठादिव्यगोरुद्राविशिताः देखागुसहस्रयोजने वदन्मानि तन्मसि नीलग्रीवाः श्रीकण्ठाः सर्वादः क्षमाचराः देखागुसहस्रयोजने वदन्मानि तन्मसि ते वृक्षे कुशक्मिञ्जरा नीलग्रीवा विलोहिताः देखागुसहस्रयोजने वदन्मानि तन्मसि ते भूतानामधिपतिवशिखा सहकप्रदिनः देखागुसहस्रयोजने वदन्मानि तन्मसि ते पथां पतिरक्षायुताः देखागुसहस्रयोजने वदन्मानि तन्मसि ते तीर्थानि प्रचरन्दिशिखास्तानि कङ्गणः देखागुसहस्रयोजने वदन्वानि तन्मसि जन्ये कुविद्यन्ति पात्रे कुविदोदनान् न देखागुसहस्रयोजने वदन्वानि तन्मसि जयेतावन्दस्तु भूयागुसहस्रयोजने देखागुसहस्रयोजने वदन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जय दिविजय खाम्बरिकमिकवातेभ्यो दशप्राचिदशदक्षिणा दशप्रतीचिदशो देशुद्वा तेभ्यो नमो अस्तु तेनो वन्दु तेनो मृडयन्तु ते जन्मवेदमः नमोऽस्तु रुद्रेभ्यो जय तेभ्यो दशप्राचित् दशदक्षिणा दशप्रतीचिदशो देशुद्वाः तेभ्यो नमो अस्तु तेनो वन्दु तेनो मृडयन्तु ते जन्तुमो दशकान्तं वेदमः नमोऽस्तु रुद्रेभ्यो जय पृथिव्यां जय खामन्यकवः तेभ्यो दशप्राचित् दशदक्षिणा दशप्रतीचिदशो देशुद्वाः तेभ्यो नमो अस्तु तेनो वन्दु तेनो मृडयन्तु ते जन्तुमो दशकान्तं वेदमः हरिः ओम भू ओम भुव ओम स्वः हरिः